ॐ श्री परमात्मने नमः। गुरुवायुपुराधीशं विष्णुं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुं। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ శ్రీమన్నారాయణీయము దశమస్కంధ పరిచ్ఛేదము 69వ దశకము రాసకేళి. కేశపాశధృతపింఛికా వితతి సంచలన్మకరకుండలం హారజాలవనమాలికాలలితమంగరాగఘనసౌరభం పీతచేలధృతకాంచికాంచితముదంచదంశుమణినూపురం रासकेळि परिभूषितं तव हि रूपमीश कलयामहे। तावदेव कृतमण्डने कलितकञ्चुळीककुचमण्डले गण्डलोलमणिकुण्डले युवतिमण्डलेऽथ परिमण्डले अन्तरा सकलसुन्दरीयुगळमिन्दिरारमणसञ्चरन् मञ्जुलां तदनुरासकेळिमयि कञ्जनाभसमुपादधाः। वासुदेव तव भासमानमिह रासकेळिरससौरभं दूरतोऽपि खलु नारदागदितमाकलय्य कुतुकाकुला वेशभूषणविलासपेशलविलासिनी शतसमावृता नाकतो युगपदागता वियतिवेगतोऽथ सुरमण्डली वेणुनादकृततानदानकलगानरागगतियोजना लोभनीयमृदुपादपातकृतताळमेळनमनोहरम् पाणिसङ्क्वणितकङ्कणं च मुहुरं सलम्बितकराम्बुजम् श्रोणिबिम्बचलदम्बरं भजत रासकेळिरसडम्बरम् श्रद्धया विरचितानुगानकृततारतारमधुरस्वरे नर्तनेऽथ ललिताङ्गहारलुलिताङ्गहारमणिभूषणे सम्मदेन कृतपुष्पवर्षमलमुन्मिषद्दिविशदाङ्कुलम् चिन्मये त्वयि निलीयमानमिव सम्मुमोहसवधूकुलम् स्विन्नसन्नतनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमं समवलम्बते स्म तव तान्तिभारमुकुलेक्षणा काचिदाचलितकुन्तला नवपटीरसारघनसौरभम् वञ्चनेन तव सञ्चुचुम्बभुजमञ्चितोरुपुलकाङ्कुरा कापि गण्डभुवि सन्निधाय निजगण्डमाकुलितकुण्डलम् पुण्यपूरनिधिरन्ववाप तव पूगचर्वितरसामृतम् इन्दिराविहृतिमन्दिरं भुवनसुन्दरं हि नटनान्तरे त्वामवाप्यदधुरङ्गनाः किमु न सम्मदोन्मददशान्तरम् गानमीशविरतं क्रमेण किल वाद्यमेळनमुपारतम् ब्रह्मसम्मदरसाकुलाः सदसि केवलं न नृतुरङ्गनाः नाविदन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बकं दिवि विलम्बितं किमपरं ब्रुवे मोदसीं निभुवनं विलाप्य विहृतिं समाप्य च ततो विभो केळिसंहृदितनिर्मलाङ्गनवघर्मलेशसुभगात्मनां मन्मथा सहनचेतसां पशुपयोषितां सुकृतचोदितः तावदा कलितमूर्तिरादधिथमारवीरपरमोत्सवान् केळिभेदपरिलोलिताभिरतिलालिताभिरबलालिभिः स्वैरमीशननुसूरजापयसि चारुनाम विहृतिं यधाः काननेऽपि च विसारि शीतलकिशोरमारुतमनोहरे सूनसौरभमये विलेसितविलासिनी शतविमोहनम् कामिनीरिति हि यामिनीषु खलु कामनीयकनिधे भवान्
पूर्णसम्मदरसार्णवं कमपि योगि गम्यमनुभावयन् ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहुमानयन् भक्तलोकगमनीयरूपकमनीय कृष्ण परिपाहि माम् भक्तलोकगमनीयरूपकमनीय कृष्ण परिपाहि माम् भक्तलोकगमनीयरूपकमनीय कृष्ण परिपाहि माम्। ॐ नमो नारायण ॐ नमो नारायण ॐ नमो नारायण। श्रीहरये नमः।